देवायज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्रविः सप्तास्यासन् परिदेह त्रिसप्तः समिदकृताः देवा यद्यज्ञं दन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रदः तेन देवा एजन्त साध्यार्यस्य तस्माद्यज्ञा सर्वहुदः संवृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च तस्माद्यज्ञा सर्वहुदः रजः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एकेचोभयादतः गावोह जज्ञरे तस्माज्जाता अजावयः यत्पुरुषं व्यदतुः कथिताव्यकल्पयन् मुखं किमस्य गौ बाहु कावुरुपादाबुच्छेदे ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु ततस्यैश्यः पद्भ्याकं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोद्यसमवर्तत पद्भ्यां भूमिर्दिशश्रोतात् तथा लोकाकं कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदने यथास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृतयवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे प्रेष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मैश्वर्यं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्म तत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो तिष्ठापितस्त्यान्तेनाभ्याम् उपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महते तन्ततकं शिलाभिस्थलं प्रत्याघोषसन्निभं तस्यान्तेश्वरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्नन् विश्वाक्षरविश्वतोमुखः सोऽग्रभग्विपचन् तिष्ठन्नाहारमचरकविः तिर्यकूर्धमदशायी रश्मयस्तस्य सन्तता सन्तापयति सन्देहमावाततलमस्तकः तस्य मध्ये वन्यशिखा अणीयो ऊर्ध्वा व्यवस्थितः नीलतोयतमध्यस्था विद्युल्लेखे वभासुरा नीवारशूकवत्तन्वी पीतावा अस्यत्यनोपमा तस्या आशिकाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षर परमस्वराट् हृदयं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् विष्णोर्नगं वीर्याणि प्रभोजं यः पार्थिवानि विममेर चागंसि यो अस्कपायदुत्तरगं सतस्तं विचक्रमाणस्त्रैदोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्त्रे स्तो विष्णो स्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओम शांति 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 ओम तच्छंयोरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपदये
दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तुद्दिपते शञ्चतुष्पते ओम शांति शांति शांति। हरि ओम। श्री गुरुभ्यो नमः। हरि ओम।